ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं जाकृतो दृष्ट्वा युद्धाय समुपस्थितौ दैवदत्स समागम्य दृष्टुमप्यागतोरणम् उपहम्य अब्रवीत् रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्तनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं भोजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको एषा तेजस्वी रश्मिभावनः एष देवान् सुरगणान् लोकान् पादिगवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रो धनदक्कालो यमश्योमो यमां पतिः पितरो वशवशाध्यायस्विनो मरुतो मनुः वायुर्वह्नि प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्य सविता सूर्य खगभूषकपस्तिमान् स्वर्णशत्रुशोभानोर्हिरण्यरेता दिवाकरः हरिदस्व सहस्रार्चि सप्तसप्ति मरीचिमान् तिमिरोन्मदनः शम्भु द्वष्टा मार्ताण्डांसुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भो शिशिरपुत्र शङ्खशिशिरनाशनः व्योमनामस्तमो वेदिरुक्कजिश्यामपारः गणं वृष्टि अमां मृत्यो विन्द्यवीधिप्लवङ्गमः आदवी मण्डले मृत्यो पिङ्गलः सर्वस्थापनः कविर्विश्व महातेजो रक्तः सर्वभवोद्भवः नक्षत्रग्रहधाराणामधिमो विश्वपावनः तेजसामपि तेजस्वी द्वादशात्मनमस्तुते नमः पूर्वाय ग्रहे पश्चिमाक्रिये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांसो आदित्याय नमो नमः नमो उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशाना स्वदेशाय सूर्याय आदित्यवर्षसे पार्श्वदे सर्वपक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मिदात्मने रुदघ्नघ्नाय देवाय ज्योतिषाम्बतये नमः तप्तशामिकराभाय वन्नये विश्वकर्मणे नमस्तमोदिस्विघ्नाय हृदये लोकसाक्षिणे नासायत्येष वैभूतं तदेव श्रुतिपभुग् पायत्येष तपत्येष वर्षत्येष कपस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष शैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाच्च कृतश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुग् येन मापत्सु कृत्येषु कान्तारेषु भयेश्च कीर्तयन् पुरुषः कच्चिन्न वसीदति राघव पूजयस्वैनमेघाक्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिञ्चने महाबाहो रावणं त्वं वदिष्यसि एवमुक्ता ददागस्यो जगाम च यथागतम् एतत्तुत्वा महातेजो नष्टशोको भवत्तदा तारयामास सुप्रीतो राघवप्रियदात्मवान् आदित्यप्रेक्षयत्वा तु परमस्य महात्वान् त्राशम्य शिशुर्भूता धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयद्येन महदा वदीदश्यसुतोऽभवत् अतरवदानिक्षरामं मुदितमना परमं प्रेक्ष्यमाणः निचिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्वरेति। ॐ मित्राय नमः, ॐ रवये नमः, ॐ सूर्याय नमः, ॐ पानवे नमः, ॐ खगाय नमः, ॐ भूषणाय नमः, ॐ हिरण्यगर्भाय नमः, ॐ मरीच्ये नमः, ॐ आदित्याय नमः, ॐ सवित्रे नमः, ॐ अर्काय नमः, ॐ भास्कराय नमः, ॐ छाया सुचलाम्बा समेत सूर्यनारायण स्वामिने नमः। ஆயிரம் கரங்கள் நீட்டி அணைக்கின்றதாயே போற்றி அருள் செய்நின் முகத்தை காட்டி இருள் நீக்கம் தந்தாய் போற்றி தூரத்தே நெருப்பை வைத்து தாகத்தை தவிர்த்தாய் போற்றி தூயவர் இதயம் போல துலங்கிடும் ஒளியே போற்றி துலங்கிடும் உயிர்கட்கெல்லாம் துணைக்கரம் தருவாய் போற்றி தாயினும் சால பரிந்து சகலரை அணைப்பாய் போற்றி ஞாயிறே நலமே வாழ்க நாயகன் வடிவே போற்றி நானிலம் முளநாள் மட்டும் போற்றுவோம் போற்றி போற்றி.